अथ तन्त्रोक्तदेवीसूक्तम्। ॐ अस्य श्रीः देवीसूक्तस्य ब्रह्मा विष्णुरुद्रादिदेवतारीशयः अनुष्टुप्छन्दः श्री त्रिशक्तिस्वरूपिणी श्रीमहादुर्गा देवता वराभय प्रसन्नमुद्राया श्रीचण्डिका देव्या वरप्रसादसिद्ध्यर्थे पाठे विनियोगः। अथः न्यास ब्रह्मा विष्णु रुद्रादिदेवता ऋषिभ्यो नमः शिरसि अनुष्टुप्छन्दसि नमः मुखे श्रीत्रिशक्तिस्वरूपिणी श्रीमहादुर्गा देवता हृदि वराभय प्रसन्नमुद्राया नाभो श्रीचण्डिका देव्या वरप्रसादसिद्ध्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। हस्तोर्हस्तप्रक्षाल्यः हस्ते अक्षतं पुष्पं चादाय भगवतीं ध्यात्वा लक्ष्मीप्रदानसमये नवविद्रुमाभां विद्याप्रदानसमये शरदिन्दुशुभ्रां विद्वेषिधर्मविजये पितमालनीलां देवीं त्रिलोकजननीं शरणं प्रपद्ये। देवीं त्रिलोकजननीं शरणं प्रपद्ये। ध्यानार्थे पुष्पं समर्पयामि। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणता स्मताम्। रौद्रायै नमो नित्यायै गौर्यै धात्रे नमो नमः। ज्योतिष्णाय चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याणे प्रणतां वृद्धये सिद्धये कूर्मो नमो नमः। नैनृत्ये भूभृतां लक्ष्म्यै सर्वाण्ये ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यातेव तथैव कृष्णायै धौम्रायै सततं नमः। अतिसौम्यातिरौद्रायै नता तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्यविधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु। कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणि मदिष्टात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चित्तरूपेण या कृत्स्नमेतद्व्याप्य स्थितां जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरे पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः हेतुरीश्वरी शुभान्यभद्राण्यविहन्तु चापदः। या साम्प्रतं चोत्यददेत्यतापिते रसमाभिरीसार्चसुरे नमस्यते। या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः सर्वापदो भक्तिविनम्रमूर्तिभिः। जय जय श्री जगजननी नमः। श्री जगदम्बार्पणम् अस्तु। त्रिगुणात्मिकायै भगवती दुर्गादेव्यै नमः। मा महाकाल्यै नमः। मा महासरस्वत्यै नमः। मा महालक्ष्म्यै नमः।